హరిణి, నీ గురించి నువ్వు ఇంట్రడ్యూస్ చేసుకోమ్మా. నా పేరు హరిణి మ్యామ్. నేను సిల్వర్ స్కూల్లో చదువుతున్నాను. 5వ తరగతి చదువుతున్నాను. ఓకే, మీ టీచర్ పేరు చెప్పు. భగవద్గీత ఎవరు నేర్పుతున్నారు? సీతా మ్యామ్. సీతా మ్యామ్. ఓకే, సో స్టార్ట్ చేద్దాము. దేహి నిత్యమవధ్యోయం దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని తత్వం శోచితుమర్హసి స్వధర్మమపి చావేక్ష న వికంపితుమర్హసి ధర్మ్యార్థ్యుత్థాశ్రయయునిత్ క్షత్రియస్య న విద్యతే యదృచ్ఛయా చోపపన్నం స్వర్గద్వారముపావృతం సుఖినః క్షత్రియా పార్థ లభन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामण्यं करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति देवयां दम्भावितस्य च कीर्तिः मरणादतिरिच्यते हयादनादु व्रतं मांस्यं ते त्वां महारथाः येषां च त्वं बहुतः भूत्वा यास्यसि लाघवम् अवाच्य वादांश बहून् वदिष्यन्ते तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं न किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा प्रोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व कर्म कौशलं न ततो युद्धाय युज्यस्व कर्म कौशलं तदस्ति पृथिव्यां वा देवेषु वा पुनः. హరిణి హరిణి ఉండు ఒక్కసారి, మళ్ళీ చెప్పు. తతో యుద్ధాయ యుజ్యస్వ. ततो युद्धाय युज्यस्व कर्म कौशलं నైవం పాపమవాప్స్యసి. नैवं पापमवाप्स्यसि न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः. ఏషా తే విహితా సాంఖ్యే. येषां ते भीता साङ्ख्ये बुद्धिर्योगे च मां शृणु बुद्ध्या युक्तो या पार्थ कर्मबन्धं प्रहास्यसि न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः. అది तत्त्वं 18th प्रकृतिजो చాప్టర్ అమ్మా. నతదస్తి పృథివ్యాం వా 18th చాప్టర్ కదా, నువ్వు సెకండ్ లో ఉన్నావు. ఏషా తే విహితా సాంఖ్యే, మళ్ళీ చెప్పు. येषा ते भीता साङ्ख्ये बुद्धिर्योगे तु मां शृणु बुद्ध्या युक्तो या पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेया कुरु नन्दन बहुशाखासनां तश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्तो विपश्यतः वेदवादरताः पार्थ नान्यदस्ति वादिनः తాని సర్వాణి సంయమ్య. तानि सर्वाणि संयम्य युक्तासीतमपरः वशयस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषु विजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधः भवति सम्मोहः सम्मोहात् भ्रमः बुद्धिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् नश्यति रागद्वेषवियुक्तैस्तु विषयानीन्द्रियैश्चरन् आत्मवश्चैर्वृते आत्मप्रसादमधिगच्छति కర్మణైవ హి సంసిద్ధిం. कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः ते प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं ऋषिलोकेषु किञ्चन ज्ञानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि यदि ह्यहन्न वर्तेय चात कर्मण्य तन्द्रतः मम आत्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीतेयुर्मे लोकाः कुर्यां कर्म चेदहं शङ्करस्य च कर्तासां सहन्यामिमां प्रजाः सक्ताः कर्मण्य विद्वांसः तथा कुर्वन्ति भारत कुर्यात् विद्वांसः तथा सक्तः शीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं శ్రేయాన్ స్వధర్మో విగుణః. श्रेयान् स्वधर्मो विगुणः परधर्मात् निश्चितात् स्वधर्मेण धनं श्रेयः परधर्मो भयावहः अर्जुन
उवाच अर्जुन उवाच अपरम् अथ केन अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अन्यच्छन्नभिवार्ष्णेय बलादेव नियोजितः श्रीभगवानुवाच काम एष क्रोधे एषः नीचो गुणसमुद्भवः महाशनो महापाप्मा वित्तेन मे वैरिणम् धूमेनाव्रियते वह्निः यदा दर्शो मलेन च तथोल्बेनावृतो गर्भः तदा तेन तमावृतम् अथ चतुर्थोऽध्यायः अथ चतुर्थोऽध्यायः अथ चतुर्थोऽध्यायः ज्ञानयोगः अर्जुन उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मुनिरिक्ष्वाकवे ब्रवीत् श्रीभगवानुवाच एवं परम्परा प्राप्तम् इमं राजर्ष योधुः భగవానువాచ ఉందా అక్కడ సారీ కంటిన్యూ एवं परम्परा प्राप्तम् इमं राजर्ष योधुः सकालेनेह महता योगो नष्टः परं तपा श्रीभगवानुवाच एवं प्रवर्तितं चक्रं नानुवर्त्यति हयः మెల్లగా अकायुरुन्धया ఉండు ముందు ఉండు మళ్ళీ చెప్పు ఏవం పరంపరా ప్రాప్తం మళ్ళీ చెప్పు एवं परम्परा प्राप्तम् एवं राजर्ष योधुः सकालेनेह महता योगो नष्टः परं तपा श्रीभगवानुवाच एवं स एवायं मया तेज्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे स्यम्हे तदुत्तमम् భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం కంటిన్యూ చేయి अर्जुन उवाच अपरं भवतो जन्म परं जन्म वस्तुतः कथमेतद्विजानीयां समादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तानहं वेद सर्वाणि न त्वं वेत्त परं तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया तदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतं कर्म संस्थापनादाय सम्भवामि युगे युगे अपि చేదసి పాపేభ్యః अपि చేదసి పాపేభ్యః अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृज्नं संतरिष्यसि यथैतां च समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुतेऽर्जुन न हि ज्ञानेन జ్ఞానాగ్ని సర్వకర్మాణి ఒకసారి మళ్ళీ చెప్పొచ్చు చెప్పు మళ్ళీ చెప్పు अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव विघ्नं संतरिष्यसि यथैतां च समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परस्य यतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति योगसन्न्यस्तकर्माणं ज्ञानसंच्छिन्न संशयम् आत्ममतं न कर्माणि निबध्नन्ति धनञ्जय योगसन्न्यस्तकर्माणं ज्ञानसंच्छिन्न అంతకన్నా संशयम् ముందు ఒక శ్లోకం ఉంది కదమ్మా అగ్నిశ్చ శ్రద్ధధానశ్చ మిస్ చేసావు अग्न्यश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसंच्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ కాదు తస్మాదజ్ఞాన సంభూతం तस्मादज्ञानसम्भूतं हृष्टं ज्ञानास्नात्मनः चित्रेणं संशयं योगमातिष्ठोत्तिष्ठ भारत సర్వకర్మాణి మనసా न సర్వకర్మాణి మనసా
సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశే నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్ న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభుః న కర్మ ఫలసైత్పుకం స్వభావస్తు ప్రవర్తతే న దత్తే కస్యచిత్ పాపం న చైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముఖ్యం త్యజం తవః జ్ఞానేన తదా జ్ఞానం येषां नाशतमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति भारत तत्पुत्रय सुधात्मानः ప్రకాశయతి తత్పరం, భారత కాదు, ప్రకాశయతి తత్పరం. प्रकाशयति तत्परं तत्पुत्रय सुधात्मानः तन्निष्ठास्तपरायणाः गच्छन्ति पुनरावृत्तिं ज्ञाननिरोधकल्मषाः विद्या विनय संपन्ने ब्राह्मणे विहस्तिनि शन चैव स्वपाके च पंडिताः समदर्शिनः యతో యతో నిశ్చరతి, యతో यतो निःस्थिति अनुश्चञ्चलमस्थिरं ततस्ततो यत् आत्मन्येव वशं नयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति शान्तरजं धर्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मापम्येन सर्वत्र समं पश्यति योजना सुखं वायि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्तु या प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वाश्च संस्थिरां चञ्चलं हि अनकृष्णा परमार्थ बलवत्दृढं तस्याहं निग्रहं मन्ये वायोरिव स दुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् आप्यासेन तु कौन्तेय वैराग्येन च गृह्यते असह्यतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तथा शक्यो वाप्तुमुपायतः अर्जुन उवाच श्रद्धयोपेतः योगाच्छलतमानसः अप्राप्य योगसंसिद्धिं काङ्गतिं कृष्ण ये तु गच्छति సర్వాణి కర్మాణి, ये तु सर्वाणि कर्माणि मयि सन्न्यस्तमपरः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुत्थतः मुक्तिसंसारसागरात् भवामि न च पार्थ मया वेशितचेतसां मय्येव मनाथस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं निसंशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगं ततः मामिच्छाप्तुं धनञ्जय अभ्यासेभ्यदमत्तोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदभ्यसक्तोऽसि कर्तुं मद्योगमाश्रितः అవిభక్తం చ భూతేషు, अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतपात्र च तज्ज्ञेयं रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितं प्रकृति इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मम भावायोपपद्यते प्रकृतिं पुरुषं चैव नित्यनादि उभावपि विकारांश गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सरसद्योनिजन्मसु రజస్తమశ్చాభిభూయ, रजस्तमश्चाभिभूय योच्यैति मन्यसे मिथ्येषव्यवसायस्य మళ్ళీ చెప్పు, प्रकृतिस्थान् రజస్తమశ్చాభిభూయ. रजस्तमश्चाभिभूय रजस्तमश्चाभिभूय 14th చాప్టర్. లేదు మ్యామ్ 14th లేదు 14 లేదా? సారీ ఓకే, సరే. యతంతో యోగినశ్చైనం
यतं तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतं तो प्रकृतात्मानः नैनं पश्यन्ति चेतसः यदादित्यगतं तेजः जगत्पादयतेऽखिलं यच्चन्द्रंसि यच्चाग्नौ तत्तेजो विद्धिमामकं गामाविश्य च भूतानि तारयाम्यहमोजसा पुष्णामि ज्योतिषिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं प्रसन्निविष्टः मत्तस्फूर्ज्ञानमपोहनं च वेदैश्च सर्वग्रहमेव वेद्यः वेदान्तकृत्वेदविदेव चाहं जामि तेजः क्षमा लोके धृतिः शौचम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीमपि जातस्य भारत दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चापि जातस्य पार्थ सम्पदमासुरीं दैवी सम्पदि मोक्षाय निबन्धाय श्रीमता माशुचम्पदं दैवीमभिजातोऽसि पाण्डव तौ भूतसर्गौ लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरशः पुरोक्तः असुरं पार्थ मे शृणु प्रकृतिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारः सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तां परिमेयां च प्रलयां तां पाश्रिताः कामोपभोगपरमाः एतावत् निश्चिताः यज्ञदानतपः कर्म यज्ञदानतपः कर्म न त्याज्यं विति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा యాక్చువల్గా ఇది ఫస్ట్ లైన్ त्याग ఫిఫ్త్ శ్లోక ఫస్ట్ లైన్ మళ్ళీ అడుగుతారా యజ్ఞదానతపः కర్మ यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्निबद्धकर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितं मतमुत्तमम् एतस्य सन्न्यासः कर्मणो नोपपद्यते मोहः तस्य परित्यागः तामसः प्रकीर्तितः दुःखमित्येव यत् कर्म कायक्लेशभयात् यत् कृत्वा राजं त्यागं नैव त्यागफलं लभेत् నియతం సంగరహితం मम నియతం సంగరహితం नियतं सङ्गरहितमरागद्वेषतकृतम् अपलाप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्र कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनिबं संक्षयं हिंसामनपेक्ष्य पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते उक्तसङ्गो n'हं वादी धृत्युत्साहसमन्वितः सिद्धसिद्ध्योर्निर्विकारः कर्ता सात्विकम् उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्रकृतस्तब्धः षट्कोणैष्कृतिकोणरसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते విషయేంద్రియ बुद्धेर्वे సంయోగాత్ विषयेन्द्रियसंयोगात् तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजनं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालसप्रमादोत्तं तत्तामसमुदाहृतम् न तदस्य पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तमिदेभिः सद्भिर्गुणैः ब्राह्मणक्षत्रिविषां शूद्राणां च परं तपः యతః कर्माणि विधिर्भक्तानि ప్రవృత్తిర్భూతానాం यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं विनाशमव्यस्यास्य न कश्चित् कर्तुमर्हति తల్లి యతః ప్రవృత్తిర్భూతానాం यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं विनाशमव्यस्यास्य అది సెకండ్ చాప్టర్ ఇది 18th చాప్టర్ స్వకర్మణ తమభ్యర్చ్య రావాలి स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवाः श्रेयान् स्वधर्मो विघ्नः परधर्मात् स्वनुष्ठितात् स्वधर्मेण धनं श्रेयः परधर्मो भयावहः ఉమ్? सहजं कर्म कौन्ते sorry श्रेयान् स्वधर्मो विघ्नः परधर्मात् स्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्
ब्रुवन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषमपि नत्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निर्निवावृताः असक्तबुद्धिः सर्वत्र चित्तात्मा विगतस्पृहः नैष्कर्मसिद्धिं परमां सन्न्यासेनाधिगच्छति। सिद्धिं सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धेः सर्वकर्मणां। కాదు నాన్న, మళ్ళీ చెప్పు. సిద్ధిం ప్రాప్తో యథా బ్రహ్మ. सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव योगेन निष्ठाज्ञानस्य या परा बुद्ध्या సమాసేనైవ विशुद्धया కౌంతేయ, యోగేన కాదు, సమాసేనైవ కౌంతేయ. तेनैव कौन्तेय निष्ठाज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ हृदस्य च वियुक्तसेवी लक्वाशी यत्तवाक्काय मानसः ज्ञानयोगपरो नित्यं वैराग्यं समुपाश्रितः మన్మనాభవ మద్భక్తః. मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्य सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। इदं కరెక్టే. इदं तेन तपस्काय न भक्ताय कदाचन न च शुश्रूषमे वाचं न च मां योऽभ्यसूयति एमं परमं प्रत्येष दास्यति भक्तिमयि परां कृत्वा मामेवैष्यत्य संशयः। ఉమ్. न च तस्मान् मनुष्येषु कश्चिन्मे प्रकृतमः न च मां भवते तस्मात् अन्यप्रियतरो भुवि हत्येषु ते च इमं धर्म्यं संवादमावयोः ज्ञानयोगेन तेनाहमिष्टस्यमिति मे मतिः। జ్ఞానయజ్ఞేన తేనాహం ज्ञानयज्ञेन तेनाहमिष्टस्यमिति मे मतिः। ఇష్టస్యామితి. श्रद्धावाननसु इष्टस्यामिति मे मतिः। ఉమ్. श्रेयान् स्वधर्म श्रेयान् द्रव्यमयाद्यज्ञानयज्ञः परं तप ఒక్క నిమిషం. జ్ఞాన యజ్ఞేన తేనాహం మళ్ళీ చెప్పు, అక్కడి నుంచి చెప్పు. ज्ञानयज्ञेन ते अत्येषु ते च इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यमिति मे मतिः। श्रद्धावान् కరెక్టే. श्रद्धावान् శ్రద్ధావానన. श्रद्धावाननसो शृणु मे परमं वचः इष्टोऽसि मे दृढमिति కాదు ततो కాదు, वक्ष्यामि శృణుయాదపి యో నరః. यो नरः। श्रद्धावाननसो शृणुयादपि यो नरः सोऽपि मुक्तस्य भाल्लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय। యత్ర अर्जुन యోగేశ్వరః उवाच కృష్ణః. यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीयुजपूतिः ध्रुवाणीतिर्मतिर्मम ॐ तत्सदिति श्रीमन्महाभारते सरसाहस्रिकायां संहितायां वैयासिक्यां श्रीमद्भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। బాగుంది నాన్న. కొంచెం సిమిలర్ వర్డ్స్ వచ్చినప్పుడు జంప్ అవుతున్నావు. అది eventual గా తగ్గుతుందిలే. తర్వాత కొన్ని చోట్ల దీర్ఘాలు వదిలేస్తున్నావు. నచా శుశ్రూషవే వాచ్యం, అది నచ శుశ్రూషవే అన్నావు, అదొకటి చూసుకో. తర్వాత ఇది మన సోపి కాదు, జ్ఞాన యజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతి. ఇష్టస్యామి దీర్ఘం వదిలేసావు అక్కడ. తర్వాత సెకండ్ చాప్టర్ లో 16th చాప్టర్ లో ప్రవృత్తించ నివృత్తించే కదా, నువ్వు ప్రకృతించ అన్నావు. ఓకే, అదొకటి మిస్టేక్ అయింది. తర్వాత 36th హతో వా ప్రాప్స్యసి స్వర్గం, ముందు శ్లోకం చెప్పమ్మా. ఒక్క నిమిషం. अतो वाननम् అవాచ్యవాదాంశ్చ బహూన్, మొత్తం ఫుల్ శ్లోకం చెప్పు. अवाच वादांश बहून् वदिष्यन्ते तवाहिताः వదిష్యంతి नन्दं తవాహితాః, వదిష్యంతి తవాహితాః. तद्वदिष्यन्त तवाहिताः తీననా వదిష్యంతి తవాహితాః. కంటిన్యూ చే. अवाच वादांश बहून् वदिष्यन्ते तवाहिताः निन्दन् तव सामर्थ्यं ततो दुःखतरं न किम्। 2 మిస్టేక్స్ అవుతున్నాయి. వదిష్యంతి, అది వదిష్యంతే కాదు.
తర్వాత సామర్థ్యం కాదు, సామర్థ్యం. ఓకే, ఇందాక కూడా ఇవే మిస్టేక్స్ చేసావు. సో ఈ 2 కరెక్షన్స్ చేసుకో. అండ్ అంతే అమ్మా. ఓకే, సో కొంచెం ఆ సిమిలర్ వర్డ్స్ ఉన్న దగ్గర కొంచెం జాగ్రత్తగా ఉండు. ఓకే. ఓకే నాన్న. ఓకే అమ్మా. బాయ్. అజయ్